ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಈ ಶಕ್ತಿಶಾಲಿ ತಿರುಪತಿ ಬಾಲಾಜಿ ದೇವರ ಮಂತ್ರವನ್ನು ಕೇಳುವುದ್ರಿಂದ ಈ ಜಗತ್ತಿನ ಎಲ್ಲ ಸುಖ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಸಂಪತ್ತು ವರ್ಧನೆ ಆಗ್ತದೆ ವ್ಯಾಪಾರ ವೃದ್ಧಿ ಆಗ್ತದೆ ಮಾಡುವ ಕಾರ್ಯದಲ್ಲಿ ಗೆಲುವು ಹಾಗೂ ವೃದ್ಧಿ ನೋಡಲಿಕ್ಕೆ ಸಿಗ್ತದೆ ಪಾಪಕ್ಷಯವಾಗ್ತದೆ ಮತ್ತು ಶನಿದೋಷ ಕ್ಷೀಣಿಸ್ತದೆ ಒಟ್ಟಾರೆ ಹೇಳುವುದಾದರೆ ಈ ಮಂತ್ರ ಜೀವನದಲ್ಲಿ ಉತ್ತರೋತ್ತರ ಅಭಿವೃದ್ಧಿಯನ್ನು ತಂದುಕೊಡ್ತದೆ ತಿರುಪತಿಯಲ್ಲಿರುವ ಬಾಲಾಜಿ ದೇವರ ದೇವಾಲಯಕ್ಕೆ ಕೋಟಿಗಟ್ಟಲೆ ದಾನ ಬರ್ತದೆ ಆದರೂ ಬಾಲಾಜಿ ದೇವರು ಬಡವರು ಹೌದು ಯಾಕಂದರೆ ತಿರುಪತಿ ಬಾಲಾಜಿ ದೇವಾಲಯಕ್ಕೆ ಬರುವ ದಾನ ಬಾಲಾಜಿ ದೇವರು ಕುಬೇರ ದೇವರಿಗೆ ಕೊಡ್ತಾರೆ ದೇವರು ತಮ್ಮ ಮದುವೆಗೋಸ್ಕರ ಕುಬೇರ ದೇವರಿಂದ ಸಾಲ ಪಡೆದಿದ್ರು ದೇವಾಲಯಕ್ಕೆ ಬರುವ ದುಡ್ಡು ಕುಬೇರ ದೇವರಿಗೆ ಬಡ್ಡಿ ಕೊಡಲಿಕ್ಕೆ ಸಾಕಾಗ್ತದೆ ಅಷ್ಟೇ ಆದರೆ ಅಸಲು ಹಣ ಹಾಗೇ ಇದೆ ಅಸಲು ಹಣದ ಬದಲಿಗೆ ಬಾಲಾಜಿ ದೇವರು ಕುಬೇರ ದೇವರಿಗೆ ಪರಶುರಾಮ ದೇವರು ಸೃಷ್ಟಿಸಿದ ಜಾಗವನ್ನು ಕಲಿಯುಗದ ಕೊನೆಯಲ್ಲಿ ಕೊಡುತ್ತಾರೆ ತುಳುನಾಡು ಪರಶುರಾಮ ದೇವರ ಸೃಷ್ಟಿ ಈ ಚಿತ್ರದಲ್ಲಿ ಕಾಣ್ತಿರುವ ಊರುಗಳು ಪರಶುರಾಮ ದೇವರ ಸೃಷ್ಟಿ ಕಲಿಯುಗದ ಕೊನೆಯಲ್ಲಿ ಈ ಊರುಗಳು ನೀರಿನಲ್ಲಿ ಮುಳುಗಿ ಹೋಗ್ತವೆ ಆ ನಂತರ ಈ ಜಾಗಗಳನ್ನು ಕುಬೇರ ದೇವರಿಗೆ ಕೊಡಲಾಗುತ್ತದೆ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಸಂಜೀವನಿ ತುಳಸಿಯಲ್ಲಿ ಸಂಜೀವನಿಯೆಂದರೇನು ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಡಿ ಅಮರತ್ವ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಪಾಲ್ಗುಣಿ ಸುಬ್ಬಪ್ಪ ಫಾಲ್ಗುಣಿಯವರೇ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ ತಿರುಪತಿ ಬಾಲಾಜಿ ದೇವರ ಕೆಳಗಿನ ಬಲಗೈ ಯಾವ ಮುದ್ರೆಯಲ್ಲಿದೆ ವರದ ಮುದ್ರೆ ಬಿ ಜ್ಞಾನ ಮುದ್ರೆ ಸಿ ಕುಬೇರ ಮುದ್ರೆ ಡಿ ನರಸಿಂಹಮುದ್ರೆ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಡಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ತಿರುಪತಿ ಬಾಲಾಜಿ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಹಾಗೂ ವಿಶ್ವಾಸದಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ತಿರುಪತಿ ಬಾಲಾಜಿ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸೊಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः ॐ वर्धनाय नमः ॐ वर्धमानाय नमः ॐ सत्कर्त्रे नमः धन्यवादु